श्रीमद् भगवत गीता पंचमो अध्याय कर्म संन्यास योगा। अर्जुन उवाच संन्यासां कर्मणां कृष्ण पुनर्योगं च सांससि यच्छ्रेया एतयोरेकां तन्मे ब्रूहि सुनिश्चिताम्। श्रीभगवानुवाच संन्यास कर्मयोगश्च निःश्रेयसकरावुभो तयोस्तु कर्म संन्यासात् कर्मयोगः विशिष्यते। ज्ञेया सा नित्या सन्न्यासी यो नादिष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो शुकां बध्नात् प्रामुच्यते। सांख्ययोग पृथग्बाला प्रवदन्ति न पण्डिताः। एकामप्यास्थिता सम्यगुभयोर्विन्दते फलं यत् सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकां सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुम् अयोगतः। योगायुक्त मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगायुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यान् शृण्वान् स्पृशान् जिघ्रान् अस्रान् गच्छान् स्वपान् श्वसान् प्रालपान् विसृज्यान् गृह्णोन्निमिषान् निमिषान्नपि। इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयान्। ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या कैवल्यैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मा शुद्धये। युक्ता कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। आयुक्त कामकारेण फले शक्तो निबध्यते। सर्वकर्माणि मनसा साम्नस्ते सुखां वशी। नवद्वारे पुरे देहि नैव कुर्वान्न कारयान्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफल संयोगं स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तज्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परम्।
तद्बुद्धयस्तदात्माना स्तन्निष्ठास्तत्परायणाः गच्छन्ति या पुनरावृत्तिं ज्ञानानिर्धृता कल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वापाके च पंडिता समादर्शिनः यैवातैर्जिता सारगो येषां साम्ये स्थिता मनः निर्दोषां हि समां ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्राहृष्येत् प्रियां प्राप्य नोदिजेत् प्राप्य चा प्रियां स्थिरा बुद्धिरसां मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेषु शक्तात्मा विन्दान्त्यात्मनि यत् सुखं सा ब्रह्मा योगयुक्तात्मा सुखमक्षयमश्नुते ये हि स्पर्शया भोगा दुःखायोनया एव ते आद्यन्तावन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैवाय षडों प्राक् शरीरा विमोक्षणात् काम क्रोधोद्भवां वेगां सा युक्ता सा सुखी नरः युवन्ता सुखो अन्तराराम तथान्तर्ज्योतिरेव यः सा योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषया क्षीणा कल्मषाः छिन्नाद्वैधायतात्माना सर्वभूतहिते रताः कामक्रोधाभियुक्तानां यतीनां यतचेतसाम् अभीतो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्वज्यां चक्षुश्चैवान्तरे भ्रुवो प्राणापान समो कृत्वा नासाभ्यन्तराचारिणो यतेन्द्रिया मनोबुद्धि मुनिर्मोक्षपरायणः विगतेच्छा भया क्रोधो या सदा मुक्ता एव सः भोक्तारां यज्ञा तपसां सर्वलोकामहेश्वरां सुहृदां सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति कर्म संन्यास योग नाम पंचमोऽध्याय सम्पूर्णम्। ओम नमो भगवते वासुदेवाय नमः। ओम।